नमो नमः श्रीमात्रे नमः। ओम खं ब्रह्म। अद्य वयं तपति संवरणं सुभद्रा धनञ्जय इति द्वयोः नाटकयोः 38 भागस्य विषये आलोचनां कुर्मः। तर्हि अयान्तु विषयारम्भं करिष्यामः। तपति संवरण सुभद्रा धनञ्जये द्वे कीदृशे काव्ये भवतः दृश्य काव्ये तपति संवरण सुभद्रा धनञ्जययोः नाटकयोः नाट्यकारः कः? कुलशेखरः। कुलशेखरः कुत्र राजा आसीत्? केरलेषु। कुलशेखरस्य समयः कः? 860 विक्रमाब्दम् अभितः। तपति संवरणे कति अंकाः सन्ति? 6 अंकाः। तपति संवरणे नायिका का? तपति। तपति संवरणे नाटके नायकः कः? संवरणः। तपति संवरणे कः विषयः वर्णितः? तपति संवरणयोः प्रेम प्रसंगाः वर्णिताः। सुभद्रा धनञ्जये कति अंकाः सन्ति? 5 अंकाः। सुभद्रा धनञ्जये नाटके नायिका का? सुभद्रा। सुभद्रा धनञ्जये नायकः कः? धनञ्जयः इत्युक्ते अर्जुनः। सुभद्रा धनञ्जये कः विषयः आलोचिताः? सुभद्रा धनञ्जययोः इत्युक्ते सुभद्रा अर्जुनयोः प्रणय प्रसंगाः आलोचिताः। सुभद्रा धनञ्जये नाटके अंगीरसः कः? शृंगारः। सुभद्रा धनञ्जये रीति का? वैदर्भी। सुभद्रा धनञ्जये वृत्ति का? केशिकी। सुभद्रा धनञ्जये गुणः कः? प्रसादः। अद्य एतावत् पर्यन्तं वयम् 38 भागस्य विषये आलोचनां कृतवन्तः। श्वः 39 भागस्य विषये आलोचनां करिष्यामः। अतः सर्वेभ्यः धन्यवादाः। नमो नमः।